संस्कृत बोधकथा शशकः कूर्मः च। नमस्कारः। अद्य अहम् एकां बोधकथां कथयामि। अस्याः कथायाः नाम शशकः कूर्मः च। पुरा एकः शशकः आसीत्, एकः कूर्मः अपि आसीत्। उभौ मित्रौ आस्ताम्। शशकः शीघ्रं धावति स्म, कूर्मः शनैः शनैः चलति स्म। एकदा शशकः अहसत्। सः अवदत्, हे कूर्म, त्वम् अतीव शनैः चलसि। कूर्मः अवदत्, मित्र आगच्छ, आवां धावनस्पर्धां कुर्वः। शशकः अवदत्, साधु, तथास्तु। स्पर्धा आरब्धा। शशकः शीघ्रम् अधावत्। सः बहु दूरम् अगच्छत्। ततः सः अचिन्तयत्, कूर्मः बहु दूरम् अस्ति, अहं किञ्चित् स्वपिमि। सः वृक्षस्य अधः सुप्तः। कूर्मः शनैः शनैः अगच्छत्। सः न अविरमत्। अन्ते सः विजयी भवेत्। ततः शशकस्य निद्रा समाप्ता। सः शीघ्रम् अधावत्, किन्तु विलम्बः अभवत्। कूर्मः स्पर्धायां विजयी अभवत्। शशकः स्वदोषम् अजानत्। सः अवदत्, मित्र, अद्य अहं पाठम् अलभे। बोधः। प्रथमः, आलस्यं न कर्तव्यम्। द्वितीयः, शनैः शनैः सातत्येन कार्यं सिद्ध्यति।